पादोपचालयामि पुनराजमणीयं समर्पयामि शुद्धाजमयं समर्पयामि मुर्गां समर्पयामि हिरण्यगर्भाय नमः प्रमुखताम्बूलं समर्पयामि ॐ मानोऽयं तेर्जातवे दोगावत्संवरदन्तगतो अभिवरगारहिक्रियामापरिपादया पार्वती पदये हर हर महादेव शंभो शंकर हर कैलासपति महाराज की तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् प्रार्थनापूर्वक नमस्कारां समर्पयामि अनेन वरोपचार पूजनेन भगवान् सर्वात्मा सर्वं श्री नीलकण्ठेश्वर स्वामी सुप्रीत सुप्रसन्नो वरदो भवतु। ఇప్పుడు స్వామివారికి ఆవాహన చేసి వరపూజ చేసినాం కదా, ఇంకా అమ్మవారికి గౌరీదేవి ఆమె పార్వతీదేవి సాక్షాత్ జగన్మాత అయినటువంటి ఆమె పెళ్లి కూతుర్ని చేసి ఆమెకు ఆవాహన చేస్తున్నాం. ओम गौरी मिमाय सलिलानि दक्षत्रे कपदे द्विपदीशा चतुष्पदे अष्टापदे नवपदे भवोषे सहस्राक्षरा परमेव्योवन्न जातवेदसे सुनदामसो ममराते यतो निदहति वेदः परिषदृष्ठानि विश्वानावे वसन्तुन्दरिदाध्यग्नेः मग्निवर्णान् तपसाज्वलन्तीं वैरोचनीं कर्मबले सजुस्तां दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शतरते नमः त्वं पारयानव्य अस्मान् स्वस्तिरति दुर्गानि विश्वाश्चवर्त्वे बहुलान वर्वे पपातो गायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्त्वं धन्ननाभादुरितादिपर्षे त्रिमन्मनसा कृणानो अस्माकं बोध्यविदाधनूनां पृथुनादितगुं सहमानमुग्रमग्निगुं भवेम परमात् सदस्तात् दुर्गानि विश्वाक्षामद्देवो अभिगमिताद्यगृहेमाधिगमेभ्य अद्धरेश जनाद्य होतानव्यस्य सच्छे वाञ्जाग्ने दशमं प्रयस्वास्मभ्यञ्जतो भगवाय स्वाहो भृज्यस्तमयिजो निजिक्यन्दवेन्द्रविस्मरण सञ्चरेमा नागस्य पृष्ठमपि संवसानो वैष्णवीर्लोकयमादयन्ताध्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। देवदेवोत्तमायाः देवता सार्वभौमायाः अखिलाण्डकोटि ब्रह्माण्ड नायिकायाः श्री पार्वती देव्याः आवाहयामि आसनं समर्पयामि।